ग्रीक् पुराणकथा रूपधरस्य प्रवासः। यः मम पतिः इव 12 परशुमूलरन्ध्रमार्गेण बाणं सम्प्रेक्ष्य लक्ष्यच्छेदनं करोति, सः एव मया परिणीयते इति पद्ममुखी निश्चितवती। वृद्धवेषेण आगतं पतिम् अभिजानती सा तस्य पुरतः एव स्वस्य निर्णयम् उद्घोषितवती। अनन्तरदिने गृहम् आक्रान्तवतां दुष्टानां पुरतः अपि एतं निर्णयं श्रावयित्वा रूपधरीयं धनुः बाणान् च सर्वेषां पुरतः स्थापितवती। तदनन्तरं दुष्टाः एकैकशः आगत्य धनुषी ज्यां योजयितुं प्रयत्नं कृत्वा असाफल्यं प्राप्य लज्जया शिरः अवनमय्य प्रतिगताः। एतत् सर्वं दृष्ट्वा दुर्बुद्धिः कालम् आहूय, भोः, धनुर्दण्डं मेधसा विलिप्य अग्निना उष्णीकरोतु इति सूचितवान्। कालः तथैव कृतवान्, किन्तु ततः अपि किमपि प्रयोजनं न सिद्धम्। एवं बाणप्रयोगविषये एव ते दुष्टाः विविधप्रयत्नान् यदा कुर्वन्तः आसन्, तदा वराहपालकः गोपालकः च ततः निर्गतवन्तौ आस्ताम्। तौ अनुसृत्य रूपधरः अपि बहिः गतवान्। तौ स्वसमीपम् आहूय रहसि, भवतां स्वामी रूपधरः यदि प्रत्यागमिष्यति तर्हि कीदृशं साहाय्यं करिष्यन्ति भवन्तः? दुष्टान् विरुध्य प्रवर्तमाने युद्धे किं रूपधरस्य साहाय्यं कर्तुम् अर्हन्ति भवन्तः? स्वाभिप्रायं निस्सङ्कोचं वदन्तु तावत् इति उक्तवान्। वयं रूपधरस्य साहाय्यं निश्चयेन करिष्यामः इति सशपथम् उक्तवन्तौ तौ। ततः रूपधरः, अहम् एव अस्मि रूपधरः, मम प्रत्यागमनात् सन्तुष्टौ भवन्तौ उभौ एव इति भावयामि अहम्। एतत् कालकम् एव मम रूपधरत्वं प्रमाणीकरोति इति वदन् पादे स्थितं कालकं दर्शितवान्। आगतः स्वामी एव इति ज्ञात्वा तौ नितरां सन्तुष्टौ। तयोः नेत्राभ्याम् आनन्दाश्रूणि निर्गतानि। तदा रूपधरः उक्तवान्, आनन्देन रमणार्थं न एषः कालः, युद्धक्षणः सन्निहितः अस्ति। आदौ अहम् अन्तः गच्छामि, धनुः दीयताम् इति वदामि, किन्तु ते धनुः न यच्छन्ति। तदा वराहपालकः धनुः आनीय मह्यं दद्यात्। ततः सः स्त्रीणां समीपं गत्वा, भवत्यः सर्वाः प्रकोष्ठं प्रविश्य द्वारपिधानं कुर्युः। महान् कोलाहलः श्रुतः चेदपि बहिः न आगन्तव्यम् इति सूचयेत्। ततः सुखप्राप्तिना सह गत्वा सिंहद्वारं पिधातव्यम्। सर्वम् अवगतं खलु इति। ततः ते एकैकशः अन्तः गत्वा स्वस्थाने स्थितवन्तः। तत्काले विपुलयोधः महता प्रयत्नेन धनुषः दण्डस्य अवनमार्थं साहसं कुर्वन् आसीत्। सर्वथा असफलः सः निराशया उक्तवान्, अहो दौर्भाग्यम् अस्माकम्, एतस्याः परिणयः प्रायः गगनकुसुमायते। रूपधरस्य अस्माकं च शक्तिविषये अजगजानन्तरम् इति स्मरतः तु मम शिरः लज्जया अवनतं भवति। अस्माकम् असामर्थ्यं दृष्ट्वा जनाः किं वदेयुः इत्येव चिन्ता मम इति। एतत् श्रुत्वा दुर्बुद्धिः उक्तवान्, अये असहायः इव भीरुः इव च वार्तालापं मा करोतु। पर्वदिने धनुर्बाणादीनां स्पर्शः न उचितः, अतः धनुः तत्र स्थापयतु। पुनः कदाचित् एतद्विषये चिन्तयिष्यामः इति। एषः विचारः सर्वेभ्यः अरोचत। सर्वेषां भोजनस्य अनन्तरं रूपधरः उक्तवान्, महाशयाः, एतद्धनुः अहं स्प्रष्टुं किं शक्नुयाम्?
भवन्तः तु अद्य धनुषः स्पर्शं न कुर्वन्ति। मदीयशक्तेः परीक्षा करणीया इति मम प्रबला अपेक्षा। भवतां यावत् सामर्थ्यं तावत्तु मम न स्यात् अपि इति। एतत् श्रुत्वा तत्रत्याः सर्वे कुपिताः। दुर्बुद्धिः रूपधरं कोपेन पश्यन्, अये दुष्ट, किं भवतः बुद्धिः अस्ति? सुरापानस्य फलं स्यात् एतत्। भवान् महता कष्टेन धनुर्दण्डं नमयितुं शक्नुयात् चेदपि तदनन्तरकाले प्राणैः वियुक्तः भवेत्। अस्माभिः कर्तुं यत् न शक्तं तत् कश्चित् वृद्धः कृतवान् इति यदि प्रसारः भवेत् तर्हि अस्माकं मानस्य का वा गतिः भवेत् इति उक्तवान्। अये दुर्बुद्धे, अलम् अतिथेः अपमानेन वृद्धः एषः धनुर्दण्डं नमयितुं शक्नुयात् इति भीतिः वा भवतः? स्पर्धायां भागग्रहणे सर्वेषाम् अधिकारः अस्ति एव खलु इति उक्तवती पद्ममुखी। भयं नास्ति इति न, वृद्धः एषः समर्थः न स्यात् एव, तथापि दैवानुग्रहः यदि स्यात् तर्हि अघटितम् अपि घटेत खलु। को वा वीरः अपमाननं सहेत इति उक्तवान् दुर्बुद्धिः। अम्ब, अहं यत् इच्छामि तस्मै धनुः दातुं मम अधिकारः अस्ति एव। मम व्यवहारस्य औचित्यं विमृष्टुम् अत्र कोऽपि न अर्हति। भवती अन्तः गत्वा स्वकार्ये निरता भवतु इति उक्तवान् धीरमतिः। एतत् वचनं श्रुत्वा आश्चर्यं सन्तोषं च अनुभूतवती पद्ममुखी। पुत्रः एवं धैर्येण व्यवहरन् अस्ति इत्यतः तस्याः महान् सन्तोषः। सन्तोषम् अनुभवन्ती सा ततः उत्थाय स्वप्रकोष्ठं गतवती। अत्रान्तरे वराहपालकः रूपधराय धनुः आनीय दातुम् उद्युक्तः। एतद् दृष्ट्वा तत्रत्याः सर्वे उच्चैः कोलाहलं कृतवन्तः। तदा भीतः वराहपालकः धनुः भूमौ स्थापितवान्। तदा धीरमतिः, भोः, एतेषां व्यवहारतः भीतिः किमर्थम्? अहम् अस्मि अत्र, धैर्येण व्यवहरतु भवान् इति वदन् वराहपालके धैर्यं पूरितवान्। एतस्मात् धैर्यं प्राप्य वराहपालकः धनुः आनीय रूपधराय दत्तवान्। ततः यत्र स्त्रियः आसन् तत्र गत्वा बहुकीर्तिम् उद्दिश्य, अस्माकं स्वामिनः आज्ञा अस्ति यत् सर्वाः प्रकोष्ठं गत्वा द्वारं पिधाय तिष्ठेयुः। महान् कोलाहलः श्रुतः चेदपि कापि बहिः न आगच्छेत् इति उक्तवान्। किमर्थम् एतादृशी सूचना इति न ज्ञातवती बहुकीर्तिः। तथापि वराहपालकस्य वचनं पालयन्ती सा अन्याभिः सह प्रकोष्ठं प्रविश्य द्वारं कीलितवती। सुखप्राप्तिः किमपि अजानन् इव व्यवहरन् प्रमुखद्वारं पिधाय आगतवान्। रूपधरः धनुः उन्नीय परीक्षादृष्ट्या क्षणकालं दृष्टवान्। सर्वे कुतूहलेन तं पश्यन्तः आसन्। रूपधरः धनुर्दण्डं सम्यक् परीक्ष्य लीलया ज्यां बद्ध्वा दक्षिणहस्तेन धनुः उन्नीय वामहस्तेन ज्यां किञ्चित् आकृष्य ठङ्कारम् उत्पादितवान्। ततः मधुरगम्भीरः नादः उत्पन्नः। सर्वे दिङ्मूढाः सन्तः रूपधरं दृष्टवन्तः। ततः रूपधरः तूणीरात् एकं बाणं स्वीकृत्य धनुषी संयोज्य लक्ष्यम् अभिलक्ष्य परशुमूलरन्ध्रे मार्गेण प्रेषितवान्। स च बाणः परशुरन्ध्रमार्गेण गत्वा लक्ष्यच्छेदनम् अकरोत्। ततः सः धीरमतिम् उद्दिश्य, वत्स धीरमते, मया भवतः मानः रक्षितः। एते भीतिम् उत्पादितवन्तः चेदपि मम शक्तिः अकुण्ठिता एव आसीत्।
इदानीं मनोविनोदः प्रचलतु नाम इति वदन् नेत्रसङ्केतेन किमपि सूचितवान्। अनन्तरक्षणे धीरमतिः एकेन हस्तेन खड्गम् अपरेण शूलायुधं च गृहीत्वा पितुः पार्श्वे स्थितवान्। रूपधरः शरीरस्थानि छिन्नवस्त्राणि अपनीय वीरगत्या उत्प्लुत्य स्वागतप्रकोष्ठमध्ये स्थित्वा पादसमीपे बाणान् प्रसार्य वास्तविकी क्रीडा इदानीम् आरब्धा। अद्यावधि यत् लक्ष्यत्वेन न परिकल्पितम् आसीत् तत् इदानीं मम बाणप्रयोगस्य लक्ष्यम् अस्ति इति वदन् धनुषि बाणं संयोज्य दुर्बुद्धिं लक्ष्यीकृत्य प्रयुक्तवान्। दुर्बुद्धिः सुरापात्रतः सुरां स्वीकृत्य पातुम् उद्युक्तः आसीत्। तावता रूपधरेण प्रयुक्तः बाणः तस्य कण्ठे लग्नः अभवत्। सुरापात्रम् अधः अपतत्। दुर्बुद्धिः अपि अधः पतितवान्। तस्य प्राणाः गताः। अनन्तरक्षणे एव तत्र कोलाहलः उत्पन्नः। सर्वे आसनात् उत्थाय आयुधानां स्वीकरणार्थम् इतस्ततः दृष्टवन्तः, किन्तु भित्तयः आयुधरहिताः आसन्। अये, अस्मान् मारयति वा भवान्? भवन्तम् इदानीम् एव यमसदनं प्रेषयिष्यामः इति वदन्तः ते उच्चैः आक्रोशनं कृतवन्तः। रूपधरः भ्रुकुटिं वक्रीकृत्य उच्चस्वरेण उक्तवान्, अये कुलकलङ्काः, अहं ट्राय् नगरात् न प्रत्यागच्छेयम् इति निश्चितवन्तः आसन् भवन्तः। अतः एव मम गृहम् आक्रम्य अत्रत्य सम्पत्तेः दुरुपयोगे उद्युक्ताः अभवन् भवन्तः। दासदास्यः निर्दयं स्वसेवायां नियोजिताः। मयि जीवति मम पत्नीं परिणेतुं प्रयत्नः अपि कृतः भवद्भिः। उच्छृङ्खलानां भवतां न पापभीतिः न वा दैवभीतिः। भो भोः, भवतां निमित्तं यमसदनद्वारम् उद्घाटितम् अस्ति। भवतः सर्वान् यमसदनं प्रेषयितुं येषः अहम् उपस्थितः अस्मि इति। अकस्मात् उपस्थितां विपत्तिं ज्ञातवतां तेषां मुखात् वचनानि न निर्गतानि। किञ्चित्कालाभ्यन्तरे आत्मनि धैर्यं प्रपूर्य विपुलयोधः उक्तवान्, भवतः कथनं सत्ययुक्तम् एव अस्ति। अनुचितः व्यवहारः अस्माभिः प्रदर्शितः। एतस्य सर्वस्य कारणम् आसीत् सः दुर्बुद्धिः एव। न केवलं भवतः पत्नीं परिणेतुम्, अपि तु भवतः पुत्रस्य मारणानन्तरं सम्पत्तिं वशीकर्तुम् अपि इच्छति स्म सः। तेन प्रेरिताः वयम् अत्र आगताः। भवतः या हानिः जाता तां वयं दातुं सिद्धाः। यावत् समग्रं परिहारधनं भवते न दीयते तावत् भवदादेशपालकाः अवश्यं भविष्यामः वयम् इति। अयि दुष्टाः, भवन्तः यत् पापकार्यं कुर्वन्तः तस्य प्राणापहरणम् एव योग्यः परिहारः। इतः पलायनार्थम् अपि नास्ति अवकाशः इति उक्तवान् रूपधरः। तदा विपुलयोधः सहचरान् पश्यन्, मित्राणि, एषः अनुक्तग्राही अस्ति। वयं सर्वे सम्भूय युगपत् एतस्य उपरि आक्रमणं करवाम। सम्भूय प्रयत्नः कृतः चेत् फलं प्राप्येत एव। मार्गं गत्वा अन्यान् अपि साहाय्यार्थम् आह्वयाम। तदा एतस्य दर्पः निगृहीतः भविष्यति इति उक्तवान्। एतावत् उक्त्वा सः खड्गम् आकृष्य रूपधरम् अभिलक्ष्य आक्रमणं कृतवान्। ततः निमेषाभ्यन्तरे रूपधरस्य बाणः तस्य हृदयस्य छेदनम् अकरोत्। तदा अन्ये सर्वे रूपधरं ग्रहीतुम् आगतवन्तः। तेषु काञ्चन धीरमतिः शूलायुधेन प्रहृतवान्। अनन्तरं पितरम् उद्दिश्य, तात, अहं भवदर्थम् एतस्य वराहपालकस्य निमित्तं च
आयुधानि आनयामि इति उक्तवान्। यावत् मत्समीपस्थाः बाणाः न समाप्यन्ते ततः पूर्वम् एव आयुधानि आनयतु तावत् इति सूचितवान् रूपधरः। धीरमतिः झटिति आयुधप्रकोष्ठं गत्वा कुन्तशूलशिरस्त्राणादीनि आनीतवान्। तानि गृहीत्वा चत्वारः अपि द्वारसमीपे स्थितवन्तः। बाणाः यदा समाप्ताः तदा धनुः अधः संस्थाप्य शूलायुधं गृहीतवान् रूपधरः। तस्य प्रहारतः बहवः मरणं प्राप्तवन्तः। ये सजीवम् आसन् तेषां साहाय्यं कृतवान् कालः। सः मन्दगत्या गत्वा आयुधप्रकोष्ठतः आयुधानि आनीय तेभ्यः दत्तवान् आसीत्। एतज्जानन् रूपधरः, धीरमते, कोऽपि कापि वा अस्मद्विरोधिनां साहाय्यं करोति खलु इति उक्तवान्। तदा धीरमतिः, अहो मूर्खता मम, आयुधानयनत्वरायाम् अहम् आयुधप्रकोष्ठस्य द्वारस्य कीलनम् एव विस्मृतवान् आसम् इति वदन् वराहपालकम् आयुधप्रकोष्ठस्य कीलनार्थं प्रेषितवान्। द्वितीयवारम् आयुधानि आनेतुं गतः कालः वराहपालकेन गृहीतः। ततः उभयपक्षयोः घोरं युद्धं प्रवृत्तम्। दैववशात् रूपधरः धीरमतिः वा विशेषतः न व्रणितौ। एतस्मिन् युद्धे देवाः रूपधरस्य पक्षम् आश्रितवन्तः आसन्। अतः विजयलक्ष्मीः रूपधरेण एव मृता। शत्रुषु उभौ भीरुस्वभावयुक्तौ सरलौ च आस्ताम्। अतः तौ सजीवं ततः प्रेषितवान् रूपधरः। स च प्रकोष्ठः शवैः पूर्णः आसीत्। रूपधरः वृद्धां दासीम् आहूय, एतं प्रकोष्ठं स्वच्छीकारयतु, शवाः बहिः अङ्गणे राशीकरणीयाः इति सेवकान् वदतु इति सूचितवान्। यदा सा स्वच्छीकारितवती तदा धूपगन्धेन प्रकोष्ठे निर्मलवातावरणं निर्मितवान् सः। अग्रिमसञ्चिकायां समाप्तिः।